ॐ अस्य श्रीरामरक्षास्तोत्रमन्त्रस्य बुधकौशिकऋषिः श्रीसीतारामचन्द्रो देवता अनुष्टुप् छन्दः सीता शक्तिः श्रीमद्हनुमान कीलकम् श्रीरामचन्द्र प्रीत्यर्थे रामरक्षास्तोत्र जपे विनियोगः। ध्यानम् ध्यायेदाजानुबाहुं धृतसरधनुषं बद्धपद्मासनस्थं पीतं वासवशानं नवकमलदलस्पर्धिनेत्रं प्रसन्नं वामङ्कारूढसीतामुखकमलमिललोचनं नीरदाभं नानालङ्कारदीप्तं दधतमुरुजटामण्डलं रामचन्द्रम्। चरितं रघुनाथस्य शतकोटिप्रविस्तरम् एकैकमक्षरं पुंसां महापातकनाशनं ध्यात्वा नीलोत्पलश्यामं रामं राजीवलोचनं जानकीलक्ष्मणोपेतं जटामुकुटमण्डितं सासितूणधनुर्वाण पाणिं नक्तं चरान्तकं स्वलीलया जगत्रातु माविर्भूतमजं विभुं रामरक्षं पठे प्राज्ञः पापाग्नि सर्वकामदां शिरो मे राघवः पातु वालं दशरथात्मजः कौशल्येयो दृशौ पातु विश्वमित्र प्रियः श्रुति घ्राणं पातु मखत्राता मुखं सौमित्रिवत्सलः जिह्वं विद्यानिधिः पातु कण्ठं भरतवन्दितः स्कन्दो दिव्यायुधः पातु भुजौ भग्नेशकार्मुकः करौ सीतापतिः पातु हृदयं जामदग्न्यजीत् मध्यं पातु खरध्वंसी नाभिं जाम्बवदाश्रयः सुग्रीवेशः कटिं पातु शक्तिनि हनुमत्प्रभुः उरु राघुतमः पातु रक्षः कुलविनाशकृत् जानुनी सेतुकृत् पातु जङ्घे दशमुखान्तकः पादो विभीषण श्रीदः पातु रामोऽखिलं वपुः। एतं रामबलोपेतं रक्षं यः सुकृति पठेत् स चिरायु सुखी पुत्री विजयी विनयी भवेत्। पातल भूतल व्योम चारिणश्चद्मचारिणः न द्रष्टमुपि शक्तास्ते रक्षितं रामनामभिः। रामेति रामभद्रेति रामचन्द्रेति वा स्मरन् नरो न लिप्यते पापैः भुक्तिं मुक्तिं च विन्दति। जगज्जैत्रैकमन्त्रेण रामनाम्नाभिरक्षितं या कण्ठे धारयेत् तस्य करस्था सर्वसिद्धयः। वज्रपञ्जरनामेदं यो रामकवचं स्मरेत् अव्याहताज्ञा सर्वत्र लभते जयमङ्गलम्। आदिष्टवान् यथा स्वप्ने राम रक्षामि हरः तथा लिखितवान् प्रातः प्रबुधौ बुधकौशिकः। आरामः कल्पवृक्षाणां विरामः सकलापदाम् अभिरामस्त्रिलोकानां रामः श्रीमंसनः प्रभु। तरुणौ रूपसम्पन्नौ सुकुमारौ महाबलौ पुण्डरीकविशालाख्यौ चिरकृष्णाजिनाम्बरौ फलमूलासिनौ दान्तौ तापसौ ब्रह्मचारिणौ पुत्रो दशरथस्तैतौ भ्रातरौ रामलक्ष्मणौ शरणौ सर्वसत्त्वानां श्रेष्ठौ सर्वधनुष्मतां रक्षकुलनहन्तारौ त्रायतां नरघूतमौ। आतसज्य धनुषा विसुस्पृशा वक्षया सुगनिषङ्गसङ्गिनौ रक्षणाय मम रामलक्ष्मणा। व्यग्रतपथि सदैव गच्छताम्। सन्नद्धः कवची खड्गी चापवाणाधरो युवा गच्छन् मनोरथानश्च रामः पातु स लक्ष्मणः। रामो दशरथी स्मरो लक्ष्मणानुचरो बली काकुत्स्थ पुरुषः पूर्णः कौसल्येयो रघुत्तमः। वेदान्त वेद्यो यज्ञेशः पुराण पुरुषोत्तमः। जानकी वल्लभः श्रीमान् प्रमेय पराक्रमः। इत्यथानि जपे नित्यं मद्भक्तः श्रद्धयान्वितः अश्वमेधाधिकं पुण्यं सम्प्राप्नोति न संशयः। रामं दुर्वादलं सामं पद्माख्यं वितवाससं स्तुम्बन्ति न विधिर्वै न ते संसारिणो नरः। रामं लक्ष्मणपूर्वजं रघुवरं सीतापतिं सुन्दरं काकुशं करुणार्णवं गुणनिधिं विप्रप्रियं धार्मिकं राजेन्द्रं सत्यसन्धं दशरथतनयं श्यामलं शान्तिमूर्तिं वन्दे लोकाभिरामं रघुकुलतिलकं राघवं रावणारिं। रामाय रामभद्राय रामचन्द्राय वेदसे रघुनाथाय नाथाय सीताया पतये नमः। श्रीराम राम रघुनंदन राम राम श्रीराम राम भरताग्रज राम राम श्रीराम राम रणकर्कश राम राम श्रीराम राम शरणं भव राम राम। श्रीरामचन्द्र चरणौ मनसा स्मरामि श्रीरामचन्द्र चरणौ वचसा गृहाणि श्रीरामचन्द्र चरणौ शिरसा नमामि श्रीरामचन्द्र चरणौ शरणं प्रपद्ये। माता राम मत्पिता रामचन्द्र स्वामी राम मत्सखा रामचन्द्र सर्वस्वं मे रामचन्द्रो दयालु नान्यं जाने नैव जाने न जाने। दक्षिणे लक्ष्मणो यस्य वामे च तु जनकात्मजा पुरतो मारुति यस्य तं वन्दे रघुनन्दनं। लोकाभिरामं रणरङ्गधीरं राजीवनेत्रं रघुवंशनाथं कारुण्यरूपं करुणाकरं तं श्रीरामचन्द्रं शरणं प्रपद्ये। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। कुञ्जतं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविताशाखं वन्दे वाल्मीकिकोकिलम्। आपदामापहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। भजनं भवबीजानां जनं सुखसम्पदां तर्जनं यमदूतानां राम रामेति गर्जनं। रामो राजमणिः सदा विजयते रामं रमेशं भजे। रामेणाभिहता निशचरचमूः रामाय तस्मै नमः। राम नास्ति परायणं परतरं रामस्य दासोऽस्म्यहं। रामे चित्तलयः सदा भवतु मे भो राम मामुद्धर। श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने। इति श्री बुधकौशिकमुनि विरचितं श्रीरामरक्षास्तोत्र सम्पूर्णम्।